श्रीगुरुभ्यो नमः। हरिः ओम्। शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांति। ओम श्रुतिस्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्। ईरिमे गुरुभिः पूर्वं पदवाक्य प्रमाणतः व्याख्याता सर्ववेदान्ताः तान् नित्यं प्रणतोऽस्म्यहम्। अस्मिन् विद्वत्सदसि पूर्वेभ्यः मध्याह्ने आरभ्य बेजावरस्वामिपादैः उपक्रमः कृतः। उपक्रमः न महोपक्रमः महोपक्रमः कृतः। तदनन्तरं श्रीजनानाम् अनुग्रहविशेषः लब्धः। तदनुसारेण अद्य द्वैतवेदान्ते आरम्भः कृतः चेदपि अद्वैतवेदान्ते समारम्भः इदानीम् आरभ्यते इति अयं विशेषः अत्र वर्तते। अत्र पंडिताः सर्वेपि समागताः। पंडिताः इत्युक्तौ ये पंडिताः ये पंडितुं भविष्यन्ति पंडिताः भविष्यन्ति ते सर्वेपि अद्य समागताः। सर्वेषां गुरवः गुरुतुल्याः वर्तन्ते मणिशास्त्रिमहाभागाः। मणिशास्त्रिमहाभागानां विषये यत्किञ्चित् वक्तव्यं तत्सर्वं तेन सर्वम् उक्तं मणिद्राविडेन मणिद्राविडः इति। अथापि मम तेषाञ्च महान् सम्बन्धः वर्तते। तस्य एतेषाञ्च नाम साम्यं रामसुब्रह्मण्यः इति। मम पुत्रापि रामसुब्रह्मण्यः एव। तत्तुल्यतया पुत्रतुल्यतया तेषां परिपालनं कृतं। तेषां सन्दर्भः स्वीकृतः। तेषां विद्याः शस्त्र व्याकरणे विशेषतः नास्ति चेदपि मीमांसायां वेदान्ते च अतीव निष्णाताः एते वर्तन्ते इत्यत्र न काचन संशीतिः। उभयमीमांसायाः शिरोमणिः उभयमीमांसा शिरोमणिरिति तस्य वस्तुतः ऊमी मीमांसा इति सर्वेषां उभयमीमांसा शिरोमणिः इति तेषां नाम। तस्मात् व्याकरणेपि यद्यत्र यत्र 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 भूषणसारादिकं यदा पठनीयमासीत् तदा तावत् अस्मद्गुरुवर्यैः इदानीं प्रिन्सिपाल् महोदयैः भूषणसाराध्ययनं सम्पन्नं कर्तव्यमिति विषयः आरब्धः। तदा एतैरेव पाठनीयम् इति यदा आसन् तदा तेषामेव सर्वमपि विषयम् अवलोकयन्ति। एवमेव खण्डखण्डखाद्यादि ग्रन्थेषु नितरां परिचयः सर्वं वर्तते। तत्र च महान् गुणः वर्तते। तेषां षष्ट्यब्दपूर्तिः वर्तते। षष्ट्यब्दपूर्तिमहोत्सवे अर्धभागः आसीत् अर्धभागः अवशिष्टः इति वर्तते। कुतः इत्युक्तौ ज्योतिषविद्ये तत्र षोडशोत्तरशतं वर्षं जीवति ऋतु छान्दोग्ये वर्तते। अत्र तु ज्योतिषविषये षष्टिः षष्टिः इति मिलित्वा तदुपरि अपि
सम्भवः वर्तते इति कृत्वा तेषां पुनः अपि द्वितीयषड्शब्दपूर्तिः भविष्यति इति मत्वा तद्रीत्या तेषाम् आशीर्वादः मया क्रियते। येषां सर्वेषामपि पण्डिताः इत्युक्तौ इदानीम् अत्र विद्यमानाः सर्वेपि एतेषां छात्राः एव, मणिशास्त्राणां छात्राः एव। तेषां प्रभावः मया वक्तुमेव न शक्यते। तेषां पुत्रः, तेषां पण्डितस्य पुत्रः द्वावपि अत्र निष्णातो वर्तते। तत्र सर्वेषां शुभकरः आशीर्वादः, तेषाम् आशीर्वादेन उत्तरोत्तरं श्रेयोभिवृद्धिः, इतोप्यधिकं महेश्वर्यावाप्तिः, आचन्द्रागम वंशाभिवृद्धिश्च भूयादिति महान्तं सम्प्रार्थ्य मया एतत् किञ्चित् आरभ्यते इति विज्ञापनं क्रियते। महान् सन्तोषः। श्री गुरुभ्यो नमः। महागुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। साध्यक्षां सभाम् अभिवन्द्य शारीरकमीमांसा शास्त्रे प्रथमाध्यायस्य प्रथमे पादे चतुर्थं समन्वयाधिकरणम् अधिकृत्य किञ्चित् आरभ्यते। सूत्रं वर्तते तत्त्वसमन्वयात्। अस्य सूत्रस्य अधिकरणद्वयं वर्णकद्वयं कृतमस्ति। तत्र प्रथमं वर्णकम् अधिकृत्य किञ्चित् उपस्थाप्यते। इतः प्राक्तनं विचारं किञ्चिदिव स्पृशामि। अथातो ब्रह्मजिज्ञासा इति प्रथमाधिकरणे ब्रह्ममीमांसाशास्त्रस्य आरम्भः समर्थितः। जन्माद्यस्य यतः इति द्वितीये अधिकरणे ब्रह्मणः लक्षणमुक्तं, तटस्थलक्षणं स्वरूपलक्षणं च। शास्त्रयोनित्वात् इति तृतीये अधिकरणे वर्णकद्वयेन ब्रह्मणः सर्वज्ञत्वसमर्थनं, वेदान्तानां ब्रह्मणि प्रामाण्यं च निरूपितम्। इदानीं चतुर्थे अस्मिन् अधिकरणे वेदान्तानां ब्रह्मणि प्रामाण्यं यत् समर्थितं तदाक्षेपः क्रियते, आक्षिप्य समाधीयते इति स्थितिः। प्रथमवर्णके आक्षेपप्रकारः अन्यादृशः, द्वितीयवर्णके च आक्षेपप्रकारः अन्यादृशः। उभयोः भेदः अस्ति। मया प्रथमवर्णकम् इदानीम् उपस्थाप्यते। प्रथमवर्णके आक्षेपस्य मूलं पूर्वमीमांसा शास्त्रीयन्यायानुसरणम् इति वक्तुं शक्यते। यतः अत्र पूर्वपक्षी आम्नायस्य क्रियार्थत्वात् आनर्थक्यमतदर्थानां तस्मादनित्यमुच्यते इति एतत् पूर्वमीमांसासूत्रम् आश्रित्य वेदान्तानां सिद्धे ब्रह्मणि प्रामाण्यम् आक्षिपति। अस्तु, आम्नायस्य क्रियार्थत्वादिति तु पूर्वपक्षसूत्रं, सिद्धान्तसूत्रं न भवति। पूर्वमीमांसायामेव अयं पूर्वपक्षः खण्डितः। तर्हि तादृशं सूत्रं स्वीकृत्य कथमत्र पूर्वपक्षः उत्थापयितुं शक्यते
इत्युक्ते शक्यते पूर्वमीमांसायाम् एतत् खण्डनं कस्मिन् अंशे कृतम् इति चिन्तनीयमस्ति। आम्नायस्य क्रियार्थत्वात् इति यो हेतुः अप्रामाण्ये उक्तः तत्र क्रियार्थत्वं येषां प्रामाण्ये उक्तः इति वक्तव्यम्। आम्नायस्य क्रियार्थत्वात् इति यः अंशः वेदस्य प्रामाण्ये अपेक्षिते हेतुः सः हेतुः यत्र नास्ति तत्र खलु अप्रामाण्यं शङ्क्यते। तद् अर्थवादमन्त्रादि स्थलं यदस्ति तत्र सर्वत्रापि क्रियार्थत्वम् अस्त्येव। अतः क्रियार्थत्वस्य व्यभिचारः कुत्रापि नास्ति इति कृत्वा विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इति सूत्रेण सिद्धान्तः कृतः। सिद्धान्ते आम्नायस्य क्रियार्थत्वं नैव निरस्तं, क्रियार्थत्वं संरक्षितं। क्रियार्थत्वं यत्र न प्रतीयते तत्रापि कथञ्चित् विध्येकवाक्यत्वादिना क्रियार्थत्वं सम्पादितं। तथा च आम्नायस्य क्रियार्थत्वात् इति अयं यः हेतुः सः सिद्धान्तसम्मतः एव भवति इति कृत्वा तं हेतुं पुरस्कृत्य अत्र आक्षेपः कर्तुं शक्यते। अस्तु, तेन सूत्रेण किं सिद्धमस्ति इत्युक्ते आम्नायो नाम वेदः, तत्र वेदान्तोऽपि अन्तर्गतः, उपनिषद्भागोऽपि तत्र अन्तर्गतः एव। तथा च समग्रस्य वेदस्य क्रियार्थत्वम् इति अयं हेतुस्तत्र सिद्धः अस्ति। क्रियार्थत्वं नाम विधेयक्रियापरत्वम् इति तस्य विवक्षितोऽर्थः। एवञ्चेत् वेदान्तेषु ब्रह्मप्रतिपादकेषु विधेया क्रिया कापि नास्ति इति कृत्वा अक्रियार्थत्वम् आगच्छति। अत एव वेदान्तानां प्रामाण्यं भवितुं नार्हति। किं यद् अक्रियार्थं तत् प्रमाणं न भवति इति व्याप्तिर्वा? तथा नास्ति। सिद्धवस्तुबोधकमपि प्रमाणं प्रत्यक्षादिप्रमाणं दृश्यते लोके, शब्दप्रमाणमपि सिद्धवस्तुबोधकं लोके दृश्यते एव। तथा च क्रियार्थत्वं नास्ति इति कृत्वा अप्रामाण्यं कथं वक्तुं शक्यते? तादृशव्याप्तिः कापि नास्ति। इत्युक्ते आम्नायस्य क्रियार्थत्वात् इत्यत्र आम्नायनिष्ठक्रियार्थत्वम् इति विशिष्य हेतुः। सामान्यतः क्रियार्थत्वं हेतुः न। यतः अक्रियार्थमपि अन्यत् प्रमाणं भवत्येव, प्रत्यक्षादिप्रमाणं भवत्येव। आम्नायस्य तु विशिष्टं किञ्चित् प्रामाण्यं भवति, तत् क्रियार्थत्वे एव निर्वहति इति मीमांसकानाम् अभिप्रायः इति ज्ञायते। तत्रापि को हेतुः? जैमिनिनापि औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः तस्य ज्ञानम् उपदेशः अव्यतिरेकश्चार्थेनुपलब्धे तत्प्रमाणं बादरायणस्य अनपेक्षत्वात् इति सूत्रे प्रमायाः एकं लक्षणमुक्तं येन प्रमाकरणस्य प्रामाण्यं निरूपितं भवति। तत्करणं प्रमाणं भवति इति। तत्र प्रमायाः किं लक्षणमुक्तम् इत्युक्ते अर्थे अनुपलब्धे तत्प्रमाणम् इति अस्ति। अर्थे इत्यनेन फलवत्वम् अपेक्षते, अनुपलब्धे इत्यनेन अज्ञातत्वम्, अव्यतिरेकश्च इति एकं पदं वर्तते। तत्र व्यतिरेकपदेन बाधकप्रत्ययो विवक्षितः। यत्र बाधकप्रत्ययो नास्ति तत्र अव्यतिरेकः, तदभावोऽपि अपेक्षते। तथा च अबाधितत्वं विषये लभ्यते। एवञ्च अज्ञात अबाधित फलवत् प्रयोजनवदर्थ विषयक ज्ञानं प्रमा, तज्जनकं प्रमाणम्। एवमेव उक्तं। तत्र क्रियार्थत्वम् अपेक्षितम् इति तु नोक्तं जैमिनिना, प्राक् नोक्तं, प्रमालक्षणकथनावसरे नोक्तं। परन्तु अत्र आगत्य आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थानाम् इति उच्यते। तर्हि कोऽभिप्रायः इत्युक्ते यद्यपि फलवत्
अनधिगत अबाधित अर्थविषयक ज्ञानत्वं प्रमात्वं। परन्तु वैदिक प्रमाणेषु यत्र प्रवृत्तिनिवृत्तिपर वचनं वर्तते तत्रैव इदं प्रमालक्षणं घटते नान्यत्र इति तेषाम् आशयः। एवमेव सर्वत्र दृश्यते। वेदान्तास्तु इदानीं विप्रतिपन्नाः सन्ति। वेदान्तभागं वर्जयित्वा अन्यत्र दृश्यते चेत् कथमस्ति इत्युक्ते विधिवाक्यं प्रमाणमस्ति, इदं लक्षणं समन्वयति। निषेधवाक्यं प्रमाणमस्ति, तत्रापि लक्षणं समन्वयति। तद्व्यतिरिक्तं किमस्ति? अर्थवादः अस्ति, मन्त्रः अस्ति, अन्यत् किमपि नास्ति। अर्थवादः मन्त्रः इति द्वयम्। अर्थवादस्य तु विध्येकवाक्यता अस्ति, अतः विधिपरत्वम् आगतं, क्रियार्थत्वम् आगच्छति। मन्त्राणामपि प्रयोगसमवेतार्थस्मारकतया विधिसम्बन्धः अस्ति। एवञ्च विधिस्पर्शं विना विधेयत्वमपि अस्ति। मन्त्राः तत्तत् कर्माङ्गतया विधीयन्ते च, एवञ्च विधिसंस्पर्शो वर्तते। तथा च वेदभागे सर्वांशेन प्रामाण्यम् ईदृशमेव दृश्यते यत् क्रियापरमेव भवति इति। विधिसंस्पर्शमन्तरेण कस्यापि वेदभागस्य प्रामाण्यं न दृष्टम्। वेदान्ताः अपि वेदैकदेशभूताः, अतः तेषामपि विधिपरत्वमेव आवश्यकम्। अस्तु, ब्रह्मणि विधिर्भवतु इत्युक्ते ब्रह्मविधिः न भवति। ब्रह्मविधिः इति क्रियाविषयत्वाद् विधेः। विधिः इत्युक्ते क्रियाविषये एव विधिः भवितुमर्हति, ब्रह्मस्वरूपविषये विधिर्न भवितुमर्हति। एवं वक्तुं शक्यते वा? क्रियाविषये एव विधिः इति। दध्नाजुहोति इति अस्ति, द्रव्यविधिः खलु, क्रियाविधिर्भवति वा? नास्ति। फलाय गुणविधिः इति उच्यते। फलाय गुणविधिस्थले क्रियापदं वर्तते वाक्ये, परन्तु तस्य विधेयत्वं नाङ्गीक्रियते। फलमुद्देश्यं, विधेयं तु कश्चन गुणविशेषः, द्रव्यं वा गुणो वा किमपि अस्ति। तर्हि क्रियाविषयत्वात् विधेः अस्ति वा? नास्ति खलु। क्रियाविषयत्वात् विधिः अयं नियमः नास्ति। इदमेव समाधानम्, इदमेव समाधानम्। एवञ्च क्रियापदेन आर्थीभावना विवक्ष्यते। भावार्थाः कर्मशब्दाः इत्यत्र इदं निरूपितमस्ति। किं विधिस्तु सर्वत्र शाब्दीभावना, विधेः साक्षात् विषयः कः इत्युक्ते आर्थीभावना अंशत्रयविशिष्टा। स्वकीय अंशत्रयविशिष्टा आर्थीभावना एव विधेया भवति। तत्र यः करणांशः वर्तते, तत्र अंशत्रये उद्देश्यांशः यः वर्तते, फलांशः भाव्यांशः, तस्मिन् विधेयत्वं नास्ति। अपरम् अंशद्वयं यदस्ति, करणांशः इति कर्तव्यतांशश्च, तत्र तु विधेयत्वम् अङ्गीक्रियते। एवञ्च अस्माकं क्रियाविधिः, गुणविधिः, द्रव्यविधिः इत्यादि व्यवहारस्तु सर्वथा आर्थीभावनाम् उपेक्ष्य नोच्यते। तत्र सर्वत्रापि आर्थीभावनायाः एव साक्षात् विधिविषयत्वमस्ति। तत्र विशेषणीभूते अप्राप्तांश प्राप्ताप्राप्तविवेकन्यायेन विधेयत्वव्यवहारः इति अस्ति। तथा च क्रियाविषयत्वात् विधेः इत्यत्र क्रियापदेन विधेयक्रिया नाम साक्षात् भावना विवक्षिता, आर्थीभावना विवक्षिता। अस्तु, तद्वद् अत्र किमपि कर्तुं शक्यते वा वेदान्ते, ब्रह्मबोधकवेदान्ते इत्युक्ते सत्यं ज्ञानम् अनन्तं ब्रह्म इति अस्ति। एतादृशानि वाक्यानि सन्ति, जगत्कारणत्वबोधकानि वाक्यानि सन्ति, तत्त्वमसि इत्यादि वाक्यानि सन्ति। अत्र किमपि कर्तुं शक्यते वा इत्युक्ते यत् तत्र तादृशस्थले एव
समीचीनं तत्तु अहम् अभिप्रायं विवृणोमि। प्रायेण अंशत्रये विशिष्टभावना एव सर्वत्र विधीयते। सा भावना अप्राप्ता चेत् यदा भावना प्राप्ता तत्र विशेषणीभूतः कश्चन अंशः नूतनः भवति, तत्र प्राप्ताप्राप्तविवेकन्यायेन तस्य इव अंशस्य विधेयत्वम् उच्यते, विधेयत्वव्यवहारः इति स्थितिः। यथा अग्निहोत्रं जुहोति दध्ना जुहोति इत्यत्र भावनाभेदो नास्ति। दध्नेन्द्रियकामस्य जुहुयादित्यत्र तु भावनाभेदो वर्तते, तत्र भावनाभेदो वर्तते इति कृत्वा तत् विशिष्टभावनाविधिः इत्येव वक्तुं शक्यते। दध्ना जुहोति इत्यादौ गुणविधिः इति यत्र उच्यते, कुत्रचित् फलविधिः इति उच्यते, तत्र सर्वत्रापि भावनाभेदो नास्ति, प्राप्ता भावना। अतः तत्र विशेषणांशः यः अस्ति स एव अप्राप्तः विधेयः इति लोके व्यवह्रियते इति स्थितिः। परन्तु इदं तु सार्वत्रिकं वर्तते। विधेयभावना एका अपेक्ष्यते, तद्विना वेदवाक्यस्य प्रामाण्यं न दृश्यते। ब्रह्मणि तु मया उक्तेषु वाक्येषु कीदृशोऽपि विधिः कल्पयितुम् अवकाशः नास्ति, कल्पयितुं न शक्यते इति स्थितिः अस्ति। तस्मात् विधिपरत्वं वक्तुं न शक्यते। अस्तु, इदानीम् एवं कर्तुं शक्यते वा इति किञ्चित् आलोचयामः। ब्रह्मविषयकम् उपासनं विधातुं शक्यते। यदा उपासनं विधीयते तदा उपासनस्य कर्मभूतं भवति ब्रह्म। ब्रह्मणः उपासनम् इति यदा उच्यते तदा ब्रह्मणः उपासना कर्मत्वं भवति। यद्यपि तत्र उपासीत इति नास्ति, तथापि अनेकत्र उपासना विधिवाक्यानि, ब्रह्मणः उपासनाविधिवाक्यानि लभ्यन्ते। अतः सत्यं ज्ञानमनन्तम् इत्यादि स्थलेपि उपासीत इति पदम् एकं योजयितुं शक्यते। कुत्रचित् उपासीत इति पदं विनापि उपासना विधिः आश्रीयते इति स्थितिः अस्ति। उपासीत इति नास्ति, परन्तु तत्र तद् उपासनाविधिः अस्ति। तादृशानि स्थलान्यपि वर्तन्ते, तत्र इदम् अपि स्वीकर्तुं शक्यते। तथा च उपासनाविधिः अस्ति चेत् इदानीम् उपासनारूपक्रियापरत्वमस्ति, अतः अप्रामाण्यं न आयाति। तदा पूर्वपक्षिणा एवमुच्यते, नास्ति अत्र अप्रामाण्यप्रतिपादने अस्माकं तात्पर्यं। वेदान्तानाम् अक्रियार्थत्वात् अप्रामाण्यम् इति कथने अस्माकं तात्पर्यं नास्ति। कथञ्चित् प्रामाण्यं संरक्षितुं क्रियापरत्वं तत्र आनेयम् इत्येव। सः प्रकारः कः इति अस्माभिर्निरूप्यते। कथम् इत्युक्ते, अनेकानि वेदान्तवाक्यानि देहभिन्नात्मबोधकानि भवन्ति। देहभिन्नात्मज्ञानं पारलौकिकफलकेषु कर्मसु अधिकारसिद्ध्यर्थम् अपेक्ष्यते, तद्विना तत्र अधिकाराभावात्। तथा च तादृशकर्मसु अधिकारिसमर्पकत्वेन उपकरोति तादृशवेदान्तवाक्यं। नाम यत् देहाद् भिन्न आत्मप्रतिपादकं वर्तते, तादृशं वाक्यं तु क्रियाविधि विधौ अपेक्षितं समर्पयति, तेन एकवाक्यतां प्राप्नोति। किञ्चित्तु वाक्यं कर्तुः उत्साहजननार्थं स्तुतिं करोति, येन उत्साहेन सः कर्मसु प्रवर्तते। श्रमवशात् बहुश्रमम् आलोच्य सः मन्दप्रयत्नः भवति, तदानीम् उत्साहजननार्थमपि प्रशंसाद्वारा कानिचिद् वाक्यानि तत्र योजयितुं शक्यते। यथा तत्त्वमसि, त्वं ब्रह्मास्त्वं सामान्य जीवः इति न, त्वं तु साक्षात् सः ईश्वर एव, त्वया किं न कर्तुं शक्यते इति रीत्या उत्साहजननार्थमपि योजयितुं शक्यते। क्वचित् तु उपासनार्थत्वं वर्तते एव वेदान्तवाक्ये। एवञ्च वेदान्तांशोऽपि समग्रतया विधिना सम्बद्ध एव इति कथने अस्माकं तात्पर्यम्।
दैनिकीये अर्थवादाधिकरणे हम्म। वेदान्तवाक्यानि सर्वाणि प्रवेश्य सर्वाणि प्रविष्टानि पूर्वपक्षानुसारेण पूर्वपक्षं सिद्धान्तानुसारेण सिद्धान्तं एवं च वेदान्तानाम् इदानीं क्रियाविधिपरत्वं स्वीकर्तव्यं स्ववाक्यगत उपासनाविधिपरत्वं वा स्वीकर्तव्यं प्रतिपादकत्वेन यद् ब्रह्मणि प्रामाण्यं पूर्वाधिकरणे उक्तं तन्न सम्भवति इति आक्षेपः। तत्र एकः इतोपि अंशः वर्तते, किमर्थम् एतावान् आग्रहः क्रियापरत्वे क्रियते? स्वरूपप्रतिपादनं यदि वेदान्ताः कुर्वन्ति तदा कः अपराधः? कश्चित् विधिनिषेधभागः क्रियापरो भवतु, कश्चित् भागः तत्त्वपरोपि भवतु, तेन भवतः कः क्लेशः वर्तते? यदि अज्ञात अबाधित फलवदर्थबोधकत्वलक्षणं प्रामाण्यम् आयाति चेत् अप्रामाण्यं कथमुच्यते त्वया? तदा तेन उच्यते सिद्धं वस्तु बोध्यते, तत्र च फलमस्ति चेत् मम प्रामाण्ये मत्सरः कोऽपि नास्ति, परन्तु प्रकृते तन्नास्ति इति वदामि। आहेय अनुपादेय बोधने सति फलं किमपि नास्ति, अतः निष्फलं भवति। स्वाध्यायोध्येतव्यः इति अध्ययनविधिना गृहीतानां वेदान्तानां निष्फलार्थबोधकत्वं न युक्तम् इति कृत्वा साफल्यं सम्पादयितुं मया प्रयत्नः क्रियते इति शास्त्रयोनित्वादित्यनेन उक्तस्य ब्रह्मणि वेदान्तप्रामाण्यस्य आक्षेपः भवति पूर्वपक्षे। एवम् आक्षेपे सिद्धान्तसूत्रं तत्तु समन्वयात् इति। तत् तु शब्देन पूर्वपक्षनिरासः क्रियते। पूर्वपक्षः न, इदानीं सिद्धान्तः उच्यते। निरासः क्रियते इति केवलम् उच्यते, निरासः द्योत्यते तु शब्देन। तत् समन्वय, तत् इत्युक्ते इदानीं ब्रह्म, तदित्युक्ते ब्रह्म। शास्त्रयोनित्वात् इति सूत्रं तथैव अनुवर्तनीयं, किञ्चित् परिवर्तनं, विभक्तिपरिवर्तनं करणीयं। तत् ब्रह्म शास्त्रयोन्येव, शास्त्रप्रमाणकम् एव। कथं निर्णीयते? शास्त्रस्य तत्रैव समन्वयः। समन्वयोऽत्र तात्पर्यं, समन्वयशब्देन तात्पर्यम् उच्यते। तात्पर्यज्ञापकानि लिङ्गान्यपि समन्वयपदेन गृहीतानि। एवञ्च उपक्रमोपसंहारौ अभ्यासो पूर्वताफलम् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये इत्युक्त लिङ्गानि सर्वाणि वेदान्ते यत्र ब्रह्म प्रतिपादनपराणि तत्र तात्पर्यगमकानि उपलभ्यन्ते। तस्मात् ब्रह्म शास्त्रप्रमाणकं भवत्येव इति अत्र निर्णयः क्रियते। लिङ्गानां तु इदानीं मया विस्तारः न क्रियते, अयमेव सूत्रार्थः। अस्तु, शास्त्रयोनित्वसिद्ध्यर्थं तात्पर्यं ब्रह्मणि वर्तते इत्येव उक्तं भवति। आं, तदपि मया चिन्तितं सम्भवति इति। ब्रह्मणः शास्त्रयोनित्वं यदस्ति तदपि वक्तुम् इष्टं शक्य, अवश्यं शक्यते। इदानीमेव वदामि। इदानीं तत् नाम शास्त्रयोनित्वं, शास्त्रयोनित्वं समन्वयात् ब्रह्मणि तात्पर्यवशात् अवगम्यते। ब्रह्मणः शास्त्रयोनित्वं तत् कुत्रचित् अत्र किञ्चित् सामानाधिकरणीयमस्ति चेदपि भवति, साक्षात् पक्षे तद् अस्माभिः परिष्कृत्य योजयितुं शक्यते। आम्, परन्तु उभयोः कः विशेषः इत्युक्ते शास्त्रयोनित्वम् अत्र आक्षिप्तं तत् साध्यं,
प्राचीनैः ब्रह्मपक्षीकृत्य शास्त्रयोनित्वं साध्यं कृतं। यतः शास्त्रयोनित्वविषये खलु आक्षेपः, अतः सः साधनीयो विषयः इति कृत्वा ब्रह्मपक्षीकृत्य शास्त्रयोनित्वं अत्र साध्यम् अध्याहृतं। सूत्रे किमपि अध्याहृत्यैव योजनीयं भवति, एवं प्राचीनैः कृतं। तत् सम्यगेव, तत्र क्लेशो नास्ति। परन्तु तत्पदेन शास्त्रयोनित्वे हेतुः साक्षात् उच्यते चेत् तदा पक्षः अध्याहर्तव्यो भवति। ब्रह्मणः शास्त्रयोनित्वं तत्रैव तात्पर्यात् इति सामान्यवाक्ये ईक्षतेरनाशब्दमिति वदति। अनन्तरम् अस्माभिः परिष्कृत्य योजनीयम्। इत्युक्ते उपक्रमा किं न न शास्त्रयोनित्वं नाम शास्त्रप्रमाणकत्वं भोः। त्वात् अस्ति अस्ति भवति। तदपेक्षया तावद्दूरं न गन्तव्यम् इति मम अभिप्रायः। तात्पर्यविषयत्वादिति पर्याप्तम्। उपक्रमादिलिङ्गावगमित वेदान्त तात्पर्य विषयत्वात् इदमेव समन्वयात्। इत्युक्ते ब्रह्मपक्षः शास्त्रप्रमाणकत्वं साध्यं न। योजनायां तथा अत्यन्तभेदः नास्ति। तत्पदेन अधिकः कोऽपि भेदः न जातः। तत्पदेन पक्षनिर्देशः कृतः, इदानीं साध्यनिर्देशः, तावदेव। तत् साधनीयं भवति भोः, तत् साधनीयम्। अतः वदामि अत्र अनुमानप्रयोगे कोऽपि भेदः नास्ति। परन्तु सौत्रतत्पदेन पक्षः निर्दिष्टो वा साध्यं निर्दिष्टं वा तत्रैव भेदः आगतः। पूर्वं पक्षनिर्देशः कृतः, साध्यं तु प्राक् बुद्ध्यस्थम् अध्याहृतं। गृहीतं चेत् पक्षः ब्रह्म अध्याहर्तव्यं, पक्षः अध्याहर्तव्यः। एवं क्रियतां भोः। ब्रह्मशास्त्रयोनि समन्वयात् पूर्वदेव कोऽपि भेदः न जातः, किन्तु साध्यं स्वीकृतम् इति। तन्न भोः तादेव नास्ति। अहम् अग्रे उपपादयामि। अस्यापि शेषः वर्तते। अत्र हेतोः सामर्थ्यं किम् इति चिन्तनीयमस्ति। शास्त्रं पक्षीकृत्य ब्रह्मवृत्तित्वं साध्यते चेत् तदपि भवितुमर्हति। सोऽपि प्रकारः कल्पयितुं शक्यते। अनेकविधः प्रकारः अत्र सम्भवति। इदानीं किमस्ति, तात्पर्यविषयत्वस्य तत्प्रमाणकत्वस्य च व्याप्तौ अनुकूलतर्कः अस्ति वा इति चिन्तनीयमस्ति। मीमांसकाः अपि स्वीकुर्वन्ति यत्परशब्दः स शब्दार्थः। यत्परशब्दः स शब्दार्थः इत्युक्ते तस्मिन्नेव विषये शब्दप्रमाणस्यैव इदम् असाधारणं रूपं वर्तते, यत् तात्पर्यविषयीभूते अर्थे प्रामाण्यम् इति। अन्यत्र कुत्रापि नास्ति। प्रत्यक्षे
यद्दृश्यते यज्ञायते तदेव तत्रैव प्रामाण्यम् अनुमाने यत् ज्ञायते तत्रैव परन्तु शब्दे तु तात्पर्य यज्ञायते तत्र प्रामाण्यमिति न यत् तात्पर्यविषयः तत्रैव शब्दस्य प्रामाण्यम् इति शब्दस्य असाधारणं रूपं वर्तते असाधारणस्वभावः द्वैविध्यमस्ति अत एव लक्षणादीनां सार्थक्यं लक्षणगौण्यादीनां सार्थक्यं भवति एवञ्च तात्पर्यविषयीभूते अर्थे शब्दः प्रमाणम् इति मुख्यः न्यायः प्रकृते च तात्पर्यविषयः ब्रह्मेति यदि एभिर्लिङ्गैर्निश्चितं तर्हि तद्बोधकत्वेन वेदान्तानाम् अवश्यं प्रामाण्यं वक्तव्यमेव तस्मिन् इति कृत्वा शास्त्रप्रमाणकत्वम् अवश्यं अनेन हेतुना साधयितुं शक्यते इति स्थितिः तत्र प्रश्नः भवति मया आरम्भे एव उक्तं ब्रह्मप्रतिपादने फलं नास्ति इति उक्तं किल तदा उच्यते तथा नास्ति ब्रह्मप्रतिपादने फलं वर्तते कथं वर्तते ब्रह्मसाक्षात्कारे सति तदज्ञाननिवृत्त्या तदज्ञानप्रयुक्तस्य सर्वस्यापि दुःखस्य निवृत्तिरस्ति तथा च फलं नास्ति इति कथं वक्तुं शक्यते अवश्यं तत्र फलं वर्तते एव एवञ्च अक्रियार्थत्वं अस्तु अक्रियार्थत्वम् इष्टम् अक्रियार्थत्वेपि फलवदर्थावबोध जनकत्वम् अस्ति इति कृत्वा वेदस्य यत् असाधारणं प्रामाण्यं तदत्र अस्ति एव नाम जैमिनिना औत्पत्तिकस्य शब्दस्यार्थेन सम्बन्धः इति सूत्रे यत् प्रामाण्यमुक्तं तत् प्रामाण्यं वेदान्तानां वर्तते एव तर्हि अर्थवादादीनां किमर्थं विधिशेषत्वं सम्पादितम् इत्युक्ते तत्र एवं रीत्या तात्पर्यगमकं किञ्चित् नास्ति विधिशेषत्वं विना तत्र साफल्यमेव कर्तुं न शक्यते इति कृत्वा विधिनात्वेकवाक्यत्वात् इत्यादिना विधिशेषत्वम् आनीतम् इति तत्र इतोपि किञ्चिदस्ति भवता सम्यक् स्मारितं यः यूपं न जानाति मीमांसकः परन्तु यूपपदघटितं वाक्यं पठति तस्य सकाशे यूपस्वरूपबोधकं किञ्चित् वाक्यं ज्ञात्रा उच्चारितं चेत् सः तद्वाक्यं कदापि अप्रमाणं न मन्येत यतः तस्य यूपस्य ज्ञानापेक्षा वर्तते मया इदानीं यूपः ज्ञातः इति कृत्वा तस्य साफल्यमेव सः मन्येत एवञ्च अप्रामाण्यं तु कथमपि तस्य नास्ति सत्यं क्लेशनिवृत्त्यपेक्षा क्लेशनिवृत्तेः किं प्रयोजनम् अन्विष्यते क्लेशनिवृत्तिरेव प्रयोजनं दुःखनिवृत्तिरेव प्रयोजनं दुःखनिवृत्त्या किं प्रयोजनम् इति पृच्छ्यते तदपि शक्यते एतम् अतिरिक्तम् अस्तु तत्तु इतः परं वर्तते तत्र श्रेयस्साधनत्वेन प्रामाण्यम् इति न सः अज्ञातांशः इति कृत्वा तदंशे प्रामाण्यमस्ति श्रेयस्साधनत्वं नाम तत्तत् फलसाधनत्वं यागादेः तत् अस्माभिः लौकिकप्रमाणेन नावगम्यते शास्त्रेणैव अवगम्यते अतः तदंशे शास्त्रस्य प्रामाण्यमस्ति न तु श्रेयस्साधनत्वबोधकत्वेनैव प्रामाण्यमिति विधेस्तु वर्तते विधेः श्रेयस्साधनत्वं वर्तते इदमेव प्रामाण्यमिति न अस्तु भोः इदानीं घटमहं पश्यामि चक्षुषा घटदर्शनं जातं पटदर्शनमपि घटेन चक्षुषा जायते
अत्र घटदर्शनं जातम् इति कृत्वा घटविषयक प्रमाजनकत्वमेव प्रामाण्यमिति वक्तुं शक्यते वा? अतः घटविषयकदर्शनं जातं चेत् घटप्रमा जाता, पटविषयकं चेत् न विषयः भिन्नभिन्नः भवति। श्रेयस्साधनत्वं तु विषयः प्रमायाः, तदेव प्रामाण्यमिति न। प्रमेयं भवति श्रेयस्साधनत्वं, श्रेयस्साधनत्वं प्रमेयं न तु तदेव प्रामाण्यम् इति भेदः अवगतः वा? इदं प्रमेयं वर्तते श्रेयस्साधनत्वम्। अस्तु, इदानीम् अत्र अग्रे अनुवर्त्यते। किञ्चित् दशवादनसमये समापयामि। किमस्ति? ब्रह्मप्रति न कश्चन कदाचित् उत्साहः भवति इति कृत्वा तत्र ब्रह्मप्रतिपादने अज्ञाननिवृत्तिः फलम् इति मया उक्तं किल। अज्ञाननिवृत्तिः फलत्वेन न परिगणयितुं शक्यते इति एते स्वीकुर्वन्ति। तस्य अन्यदपि किञ्चित् फलम् अपेक्षते इति। आम् आम्, अन्यदपि किञ्चित् फलम् अपेक्षते इति एतेषाम् आशयः। अपेक्षते, तदा एव आगन्तुं शक्यते इति। अस्तु, अयमेव आक्षेपः अत्र भवतु। एतस्य किं समाधानम् इति पश्यामः। सर्पं यः पश्यति रज्ज्वां, तस्य नायं सर्पः इति कथने सति भीतिनिवृत्तिर्जायते। सिद्धवस्तुबोधनेपि तत्र फलमस्ति इति ज्ञायते। परन्तु तद्वद् अत्र भवति वा न वा इत्युक्ते उत्तरवर्णके सः विषयः, सः इदानीं मया न उत्थाप्यते। सः विषयः इदानीं न उत्थापनीयः। अस्तु, कण्ठगतचामीकरन्यायः उच्यते। कण्ठे एव स्थितं वस्तु अन्यत्र गतं नष्टम् इति बुद्ध्या अन्विष्य यदा प्राप्नोति तदा किं नूतनं लभ्यते? किमपि नास्ति। अज्ञाननिवृत्तिरेव फलं। तर्हि अज्ञाननिवृत्त्या तस्य सन्तोषो भवति वा न वा? भवति। एवमेव दुःखनिवृत्तेरपि उदाहरणं भवति। यथा इदं सुखस्य कृते तथा दुःखनिवृत्तेरपि उदाहरणम् ईदृशमेव लब्धुं शक्यते। तावदेव न, अन्यद् वर्तते। एतैरुच्यते, इदं ग्रन्थस्थं मया कल्पयित्वा नोच्यते। अयमाक्षेपः ग्रन्थस्थः वर्तते। कण्ठचामीकरन्यायोदाहरणं न युक्तं, न सम्यक्। तत्र अज्ञात कण्ठगतचामीकरप्राप्तिः न फलं, किन्तु तज्जन्यम् अपरं सुखं फलं। सुखमेव फलम्। एतावत्पर्यन्तं सः अतीव दुःखम् अनुभवन्नासीत्, नष्टम् इति। सर्वस्यापि तादृशः अनुभवः अस्ति। कदाचित् विस्मृतं चेत् कुत्र स्थितं कुत्र अस्माकमपि भवति खलु। तथा च तादृशदुःखनिवृत्तिः सुखप्राप्तिः इदं द्वयमपि तत्र निरूपयितुं शक्यते। न क्रियतां किमपि अस्ति इति एतावता सुखं भोः, किमपि मालाकार्यं कर्तव्यमिति। अस्तु, तदपि अस्ति, तत्तु अन्यत्। मालायाः अग्रिमं यत्किमपि फलं सम्पादयितुं शक्यते मालया इति अन्यत्। परन्तु प्राप्तिमात्रेण तत्काले जायमानम् एकं सुखमस्ति, दुःखनिवृत्तिः अस्ति। दुःखनिवृत्तिः सुखप्राप्तिः एतदेव फलं। कण्ठगतचामीकरप्राप्तिः फलं न भवति। अतः तद् अत्र दृष्टान्ततया नोदाहार्यम् इति केचन आक्षिपन्ति। तत्र इदं समाधानं दीक्षितेन्द्रैः उच्यते, एवं नास्ति। भवता किं क्रियते? भवदपेक्षया अस्माकं रीतिः उत्कृष्टा वर्तते इति निरूप्यते। भवता किम् अभिप्रेत्य एवम् उच्यते? फले पर्यवसानं नाम सुखप्राप्तौ दुःखनिवृत्तौ वा पर्यवसानम् अपेक्ष्यते प्रमाणस्य। इदमेव खलु अभिप्रेत्य उच्यते। तादृशस्थले कण्ठगतचामीकरं सः प्राप्नोति इत्युक्ते प्राप्तिमात्रेण फलं नास्ति, अन्यत् सुखं जायते, दुःखनिवृत्तिर्जायते,
तदेव फलं स्वीकृत्य तत्र सिद्धवस्तुबोधकप्रमाणस्य प्रामाण्यम् इति त्वया इष्यते। एवं यदि उच्यते तर्हि अत्र यत् बोध्यं वस्तु तत् परमानन्दरूपं वस्तु इति कृत्वा आत्मरूपं वस्तु इति कृत्वा साक्षात् आनन्दाविर्भावः फलं वर्तते। तत्र तु भवदुक्तदृष्टान्ते चामीकरस्य साक्षात् आनन्दरूपत्वं नास्ति, तेन आनन्दः अन्यः साधनीयः वर्तते, परन्तु अत्र तु विषयः साक्षात् आनन्दरूपो भवति इति कृत्वा साक्षादेव अस्य प्रमाणस्य आनन्दाविर्भावजनकत्वम् अस्ति इति आगतम्। अज्ञात प्राप्त्यर्थं पुनः चिन्तनीयं स्यात् तत्र उक्तरीत्या। अत्र तु ब्रह्मणः अभिव्यक्तिमात्रेण फलाकाङ्क्षा निवर्तते। इदमेव अस्माकम् आनन्दसाक्षात्कारः इति कृत्वा ततः परं तेन किं कार्यम् इति आकाङ्क्षैव नास्ति। तर्हि साफल्यमस्ति वा न वा? अस्यैव साफल्यं। तथा च जैमिनिना यत् कुत्र अस्तु अस्तु भोः यजमान पश्य क्षणं यजमान क्षणं भोः किञ्चित् शृणु यजमानः प्रस्तरः इति प्रस्तरस्य स्तुतिः भोः। किन्तु अधुना अस्माभिः किं क्रियते इत्युक्तौ तत्र कथञ्चित् सुखसम्पत्तिः एव प्रयोजनत्वेन अपेक्षते इति उक्तं। इदं वा यदि जातं नाम सुखं वा इति उत्पन्नं तर्हि तत्रैव आकाङ्क्षाशान्ता अन्यत् किमपि न अपेक्षते। तेनैव पश्यते तत्त्वस्यापि वाक्येन उत्साहजननार्थं किञ्चित् उच्यते इति आचार्यैः वर्णितम्। तस्य उत्तरम् आगमिष्यति भोः। पूर्वपक्षे यदि यदि उक्तं तस्य सर्वस्यापि समाधानं वक्तव्यमस्ति। एवमस्ति, वैदिकस्य शब्दस्य विशिष्टं प्रामाण्यं निरूपितं। यत् फलवत्वमपि तत्र घटकं वर्तते, फलवत्वम् इति चिन्तनीयं। यथा कथञ्चित् यत्किञ्चित् कार्यमात्रं फलम् इति स्वीकृत्य न, इष्टलक्षणं फलं भवति। इच्छाविषयत्वम् अत्र विधेयस्य प्रशंसा कस्य इष्टा? विधेयः यः कोऽपि अस्ति प्रस्तरादिः वर्तते, तस्य प्रशंसा क्रियते चेत् तस्य प्रशंसा भवतु इति यजमानः इच्छति वा? प्रस्तरस्य इच्छा वर्तते वा? प्रस्तरः इच्छति वा? मम नास्ति। तत् तिष्ठतु भोः, अत्र प्रदर्शयामि। न इदं प्रदर्श्यते चेदेव तत्त्वमसि इत्यत्र का स्थितिः इति ज्ञातुं शक्यते। स्थापितं भोः, तत्सर्वं सिद्धं। न भवति इति कः अर्थः वर्ण्यते? कीदृशोऽर्थः वर्ण्यते? स्वेच्छया यः कोऽपि अर्थः वर्ण्यते वा? भो, यावत्पर्यन्तं विध्येकवाक्यता नास्ति तावत्पर्यन्तम् अस्य वाक्यस्य कः अर्थः वर्णनीयः इति नैव निश्चेतुं शक्यते। नैव अवगन्तुं शक्यते। ओहो, भवता कश्चन वाक्यार्थः श्रूयते, तेन कस्य प्रशंसा भवति, कस्य वा सुखं भवति? वायुः शीघ्रं गच्छति,
एतद्वाक्यं वायुः शृणोति वा वायोः अहं शीघ्रगामी इति ज्ञानं भवति वा अत एव अनुवादस्थले अज्ञाननिवृत्तिरपि वक्तुं न शक्यते अनुवादस्थले प्रागेव ज्ञातमस्ति तर्हि तस्य अर्थवादेन निर्देशः क्रियते तदानीम् अज्ञाननिवृत्तिः इत्यपि वक्तुं न शक्यते तन्नास्ति बाधितस्थले किं कुर्मः एवं नास्ति एतत् सर्वं ग्रन्थारूढं सिद्धमस्ति तस्मिन् अधिकरणे यत् सिद्धं तत्र पुनः आक्षेपः इत्युक्ते सः अन्यः विचारः एवञ्च तत्सर्वं सिद्धवत्कृत्य तादृशमेव अत्राप्यस्ति तत् सिद्धवत्कृत्य एव खलु तेन आक्षेपः कृतः अतः तदुपरि गम्यते चेत् अन्यः विचारः भविष्यति परन्तु अत्र सः न्यायविरोधः अस्मिन् अधिकरणे परिहरणीयः तावदेव तथा च किं जातम् आनन्दाभिव्यक्तिरूपत्वात् वेदान्तजन्यसाक्षात्कारस्य पुनः फलान्तरान्वेषणं नास्ति इति कृत्वा पूर्वोक्तप्रमालक्षणं घटते तस्मात् प्रामाण्यमस्ति भाष्यकारैरत्र उक्तं न च अनुमानगम्यं शास्त्रप्रामाण्यं येन अन्यत्र दृष्टं निदर्शनम् अपेक्षेत इति भाष्ये उक्तम् इदम् अतीव मुख्यं वाक्यं वस्तुतः प्रत्यक्षस्य यत् प्रामाण्यमस्ति तत् अनुमानगम्यं न द्रष्टुं शक्यते अस्माभिः प्रत्यक्षम् इन्द्रियं खलु करणं तत् प्रमां जनयति इत्येतत् मया तु कथं ज्ञातव्यम् अनुमानेनैव ज्ञातव्यं भवति तत् प्रमागतं प्रमात्वं साक्षिणा गृह्यते प्रमाकरणत्वं अन्वयव्यतिरेकाभ्याम् अनुमेयम् इन्द्रियादेः प्रमाकरणत्वम् अनुमानादेः का स्थितिः इत्युक्ते ज्ञातं सत् तत् हेतुः इति कृत्वा तस्य प्रमाकरणत्वं साक्षादेव ज्ञायते तत् अनुमेयम् इति न भवति धूमं दृष्ट्वा स्वप्रकाश इति न धूमं दृष्ट्वा खलु वह्निः अनुमीयते सर्वत्र एवं तर्हि ज्ञातस्य ज्ञायमानस्य धूमस्य तत्र यदा करणत्वं वाच्यं तदा तद् न अनुमेयम् अस्माभिः साक्षात् ज्ञायते धूमं दृष्ट्वा एव मया वह्निः अनुमीयते इति एवञ्च ज्ञातः धूमः करणं शक्तिः इति न तन्नास्ति भो अत्र तु करणत्वं नाम कार्यनियतपूर्ववर्तित्वं तावदेव नाम ज्ञानं यदा गृह्यते तदा विषयेण सहैव गृह्यते धूमज्ञानं कारणमिति निश्चितं चेत् तदानीं ज्ञातस्य धूमस्य विषयस्य यत् कारणत्वं तत् पुनः न अनुमेयमस्ति भो ज्ञातस्य अतएव कारणत्वं सर्वत्र प्रत्यक्षगम्यमिति मया नोच्यते कारणत्वं ज्ञातस्य यत्र कारणत्वम् उच्यते ज्ञानस्यैव कारणत्वं ज्ञानस्य कारणत्वं भवता अनुमानेन अन्वयव्यतिरेकाभ्यां गम्यं अवश्यं शक्यते अवश्यं गृह्यते तत्र कः अंशः कारणत्वांशप्रविष्टः अस्माभिः अनुमेयः भवति इत्युक्ते अनन्यथासिद्धत्वांशोऽपि वर्तते खलु तत्सर्वं प्रत्यक्षेण झटिति न ज्ञातुं शक्यते तदर्थं तु कश्चन प्रयासः अपेक्षते परन्तु यत्र सिद्धमस्ति एतत् सर्वं ज्ञाने यदा सिद्धमस्ति धूमज्ञाने व्याप्तिज्ञाने यदा कारणत्वं वह्निज्ञानजनकत्वं सिद्धं
तदा तद्विषये कारणत्वव्यवहारार्थं पुनः अनुमानान्तरं नैव अपेक्षते। धूमे धूमे धूमज्ञाने तु अन्वयव्यतिरेकाभ्यामेव कारणत्वम् अवसेयं धूमज्ञाने, परन्तु ज्ञाने कारणत्वं निश्चितं चेत् धूमे तद्विषये पुनः कारणत्वान्वेषणार्थम् अन्यः व्यापारो नास्ति। अयं अपूर्वविषयः अयं। ज्ञाने गृहीतं चेत् ज्ञानविषये पुनर्ग्राह्यमिति नास्ति, तदन्यत् सः अन्यः विषयः। इदानीं तावदेव एवं अन्वयव्यतिरेक सहकृत प्रत्यक्षादिगम्यं भवति कारणत्वं प्रत्यक्षेण क्वचित् अनुमानेन। एवमेवं अत्र तु शब्दस्य प्रामाण्यं तु ज्ञातस्य शब्दस्यैव खलु, पदज्ञानं करणं चक्षुषः अनुमानेनैव नास्ति। यदा इन्द्रियं खलु, इन्द्रियं तु अतीन्द्रियं वर्तते, तद् प्रत्यक्षेण तत्र कारणत्वं ग्रहीतुं न शक्यते इति स्थितिः। शास्त्रं तु शब्दप्रमाणमिति कृत्वा तज्ज्ञानस्य कारणत्वं सिद्धं चेत् तस्मिन् कारणत्वं सिद्धमेव। समीचीनं? तदर्थं प्रमाणान्तरं नापेक्षते। एवञ्च शास्त्रस्य प्रामाण्यं मया केनचित् दृष्टान्तेन साधनीयमिति अस्ति वा? नास्ति। भवता किं कृतं? शास्त्रे कर्मकाण्डभागस्य प्रामाण्यं क्रियासंस्पर्शम् अन्तरेण न दृष्टं मास्तु। तद्दर्शनं मम किमर्थमपेक्षते? भवता किम् अनुमातव्यं वा? अनुमानेन साधनीयं वा? वेदान्तानां प्रामाण्यं नास्ति खलु। अनुमानेन प्रामाण्यं साधनीयं चेत् तर्हि सजातीयः दृष्टान्तः तत्र अपेक्षते। अत्र न अनुमेयं वर्तते। न च अनुमानगम्यं शास्त्रप्रामाण्यं येन अन्यत्र दृष्टं निदर्शनम् अपेक्षेत। शास्त्रात् अस्माकं ज्ञानं भवति चेत्, ज्ञानञ्च प्रमा भवति चेत् तर्हि शास्त्रस्य प्रामाण्यं केन अपन्नोतुं शक्यते? नैव अपन्नोतुं शक्यते इति। न तथा न। अनुमानं वा अर्थापत्तिर्वा द्वयमपि नापेक्षते। तत्र शास्त्रात् मम ज्ञानं भवति इति ज्ञातं चेत् तदानीं शास्त्रस्य प्रामाण्यसाधनार्थं मम अर्थापत्तिर्वा अनुमानं वा किमपि नापेक्षते। इदमेव पर्याप्तम्। ज्ञातस्थले सर्वत्र एवमस्ति इति आलोचितं। ज्ञातं यत् करणमुच्यते तत्र सर्वत्रापि ज्ञानस्य करणत्वं तु भवता साधनीयमेव। तज्जातं चेत् अनन्तरं तद्विषयस्य करणत्वसाधनार्थं पृथक् प्रयासः नापेक्षते। नास्ति भोः, आयासेव न जातः, सः सिद्धः अस्ति खलु। पदज्ञानस्य एतादृश ज्ञानजनकत्वम् अस्ति खलु, वाक्यार्थज्ञानजनकत्वं तत् सिद्धमस्ति, लोकतः सिद्धं, लोकतः सिद्धमस्ति, सिद्धमेव तेनापि न अपन्नोतुं शक्यते। सः अत एव केवलं शास्त्रस्यैव प्रामाण्ये सः विप्रतिपद्यते। सामान्यतः लौकिकवाक्यस्य प्रामाण्ये तस्य विप्रतिपत्तिर्नास्ति। तथा च वेदप्रामाण्यस्य कथमपि भङ्गः नास्ति। पूर्वपक्षे किमुक्तं? देवकर्तृसमर्पणपरत्वम्, अर्थवादत्वेन स्तुतिपरत्वम् इति उक्तं वा? अर्थवादानां विधिना सह पदैकवाक्यता इष्टा मीमांसकानां। पदैकवाक्यता च सन्निहितस्थले एव भवति। इदं तु प्रकरणान्तरेण दूरे वर्तते, विधिसन्निधौ नास्ति। तर्हि कथं पदैकवाक्यता स्यात्? भवति। अत एव मया पदैकवाक्यता सिद्ध्यर्थं सः पाठः अपेक्षते। दूरस्थितयोः पदैकवाक्यता नास्ति, सन्निधानमपेक्षते। एतदर्थमेव किं वायव्यग्श्वेतमालभेदभूतिकामः इति एकं विधिवाक्यं स्वीकृत्य
तत्सन्निहितानि 10-15 वाक्यानि सर्वाणि मिलित्वा एकया लक्षणया प्राशस्त्यं बोधयन्ति, समग्र समुदाय लक्षणया प्राशस्त्यं बोधयन्ति। झटिति उपस्थितमस्ति, शाब्दबोधे तस्य भानं भवति इति स्थितिः। एवञ्च इदं कुत्रचित् अस्ति, अन्यत्र कुत्रचित् अर्थवादः अस्ति चेत् तत्र विध्यर्थवादयोः सम्बन्धो नास्ति इति स्थितिः। वेदान्तेषु वर्तते कर्तृप्रतिपादनं, विधिकाण्डे वर्तन्ते कर्मविधयः, तर्हि स्थावकत्वेन तु इदं नैवेष्टं, मीमांसकानामपि इदं नेष्टम्। पश्यमृगो धावति तत्रैव सन्निहितं भोः। यजमानः प्रस्तरः इत्यत्र खण्डदेवाचार्यैः कदाचित् अर्थवादानाम् अत्रैव वाक्यसमाप्तिं स्वीकृत्य विधिना सह वाक्यैकवाक्यता अपि सम्भवति इति एकः पक्षः उक्तः, सम्भवति इति उक्तम्। यदा यजमानः प्रस्तरः इत्यस्य एकस्मिन् पदे लक्षणां स्वीकृत्य अत्रैव वाक्यार्थः प्रस्तर प्राशस्त्यपरः वाक्यार्थो वर्ण्यते चेत् तत्र वाक्यैकवाक्यता अपि भवतु इति केवलं स्वीकृतं, परन्तु तत् विधिसन्निहितमेव वाक्यम्। उत्तरं बर्हिषः प्रस्तरगं साधयति इति तत्रैव विधिः समीपे वर्तते इति कृत्वा तत्र पदैकवाक्यतायां क्लेशो नास्त्येव। अस्तु, एवञ्च प्रकरणान्तरे स्थितत्वं वर्तते एकम्। कर्तृदेवतादिप्रतिपादनेन शेषार्थत्वम् इत्यत्र स्थावकत्वापेक्षया इदम् अन्यत्। कर्तृप्रतिपादनेन तु विधिना एकवाक्यत्वं कर्तुं शक्यते दूरस्थस्यापि, तदा वाक्यैकवाक्यता एव इष्टा, न तु पदैकवाक्यता। तर्हि तत् कर्तुं शक्यते इत्युक्ते तदापि प्रकरणान्तरमेव बाधकं भवति। प्रकरणान्तरं कथं बाधकं भवति? दूरे स्थितमपि यस्य येनार्थसम्बन्धः दूरस्थेनापि तेन सह अर्थतो ह्यसमर्थानाम् आनन्तर्यम् अकारणम् इति अस्ति वार्तिकं। तर्हि दूरे स्थितस्यापि सङ्ग्रहः कर्तुं शक्यते खलु इत्युक्ते शक्यते, परन्तु दूरे स्थितस्य अन्यत्र उपयोगः स्वस्थले स्वप्रकरणे यदि उपयोगो नास्ति तदा दूरस्थितेन सम्बन्धः कर्तुं शक्यते। अत्र तु यत् प्रतिपादनमस्ति तत्सर्वमपि स्ववाक्योपात्तस्यैव अर्थस्य उपपादनाय समर्थं भवति, तत्रैव अपेक्षितं वर्तते। तर्हि अस्यां दशायां कर्तृदेवतादिप्रतिपादनपरत्वेन दूरस्थविधिवाक्ये सह अन्वयः कर्तुं न शक्यते इति अभिप्रायः। एवञ्च मीमांसा न्यायविरोधः वेदान्तानां ब्रह्मणि प्रामाण्ये स्वीकृते न भवति इत्याशयः। एवञ्च पूर्वमीमांसाशास्त्रविरोधात् अत्र ब्रह्मणि प्रामाण्यं न सम्भवति इति अयमंशः अत्र नास्ति। परिनिष्ठितवस्तुप्रतिपादनं क्रियते चेत् सापेक्षत्वलक्षणम् अप्रामाण्यं भवति इति पूर्वपक्षे एका रीतिः। यथा परिनिष्ठितं वस्तु प्रमाणान्तरेणापि अवगन्तुं शक्यते, तदा केवलं शब्दप्रमाणेनैव अवगम्यं तत् इति वक्तुं न शक्यते इति कृत्वा अनन्यवेद्यत्वलक्षणं शास्त्रयोनित्वं बाधितं भवति। सामान्यतः शास्त्रप्रामाण्यम् इदानीं न बाधितं भवति, किन्तु शास्त्रैकवेद्यत्वरूपं प्रामाण्यं तु तत्र बाधितं भवति इति कृत्वा एकम् अप्रामाण्यं सापेक्षत्वलक्षणम् अप्रामाण्यं शङ्क्यते। तस्य तु किं समाधानम् इत्युक्ते ब्रह्म यद्यपि परिनिष्ठितं वस्तु तथापि न अन्येन केनापि प्रमाणेन अवगम्यते इति कृत्वा तद् यथा योग्यं तथैव वर्तते इति कृत्वा शास्त्रैकवेद्यत्वं तत्र अस्ति। अतः अनन्यविषय ब्रह्मतात्पर्यकत्वात् वेदान्तानां ब्रह्मणि प्रामाण्यम् इति सिद्धम्।